रक्ष्यो वारिष्ठानेमिः स्वस्ति नो बृहस्पतिर्दधातु पायः पृथिव्यां पाय ओखधीखोपायो दिव्यान्तरिक्षे पायोधाः पायस्वतीः प्रदिशः शान्तु महजं विष्णोरराटमसि विष्णोः स्नपतरेस्थो विष्णोस्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निरदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठ्याय नमः श्रेष्ठ्याय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ततपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा मे अस्तु सदा शिवोऽम शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तयाम्यायुखे नाद्याय प्रजननाय राजस्पोखाय सुप्रजास्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुव जदभदरन्तन्न आसुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओ